आ देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी महात्म्यं विधियोऽध्यायः महिषासुरसैन्यवतः न्यासः ॐ अस्य श्रीमध्यमचरित्रस्य विष्णु ऋषिः उष्णिक्षन्तः महालक्ष्मीर्देवता चाकम्परीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थे अत्तार्थे जबे विनियोगः महालक्ष्मीध्यानम् ध्यानम् ॐ मक्षस्रक्परशुं कथे सुलिसं पद्मं धनुकुण्डिकां दण्डं शक्तिमसिञ्च चर्म जलचं खण्डां सुराभाजनं चूलं पाससरचने च तदतिं हस्ते प्रभालप्रभां सेवे सौरिपमर्तिनीमिह महालक्ष्मीं सरजस्तिदां ॐ ह्रीं ऋष्य उवाच देवासुरमभूत्युत्तं पूर्णमप्तछदम्पुरा महिषेश्वरनामदिबे देवानां च पुरन्तरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलां देवानिन्द्रो भून्महिषासुरः तथा पराजिता देवा बद्मयोनिं प्रजापतिं पुरस्कृत्य कदास्तत्र यत्रे च गरुडत्वजौ यदा वृद्धं दयोस्तद्वन्महिषाशुरचेष्टितं त्रितसाकदयामाशुर्देवाभिभवविस्तरं सूर्येन्द्राज्ञे निलयन्तूनां यमस्य वरुणस्य च अन्येषां च अधिकारां च स्वर्गान् निराकृता सर्वे भुवि विचरन्ति यदा मर्द्या महिषेण तुरात्मना ये दत्त्वकथितं सर्वमरारिविचेष्टितम् चरणं वप्रपन्ना स्मो वदस्तस्य विचिन्त्यतां इत्थं निसंस्य देवानां वसांसि मधुसूतनः चकारकोभं सम्भुच्छ प्रकुटिकुटिलान्नौ ततोधिकोपूर्णस्य चक्रिणो बदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणचङ्गरस्य च चै। अन्येषां चैव देवानां चक्रादीनां शरीरतः निर्गतं सुमगद्देजस्तच्छैक्यं समगच्छत अधीव तेजसकूटं ज्वलन्तमिव पर्वतं सुस्ते सुरास्तत्र ज्वालाव्याप्तदिकन्तरम् अतुलं तत्र तत्तेज सर्वदेव शरीरजं एकस्तं तद बोण्डारी व्याप्तलोकत्रयं द्विसा यदभूक्षाम्भवं तेजस्तेन जयदधन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन सनयोर्युक्मं मदं चैन्त्रेण साभवद् वारुणेन च जङ्कोरु निदम्बस्तेजसा भुवः प्रक्मनस्तेजसाबाधौ तदङ्गुल्योकतेजसा वसूनां कराङ्कुल्यः कौबेरेण च नासिका तन्दा सम्भूता प्राजापत्येन तेजसा नयनत्रितयम् जज्ञे तथा तेजसा भ्रुवौ च सन्ध्ययोजस्तेजश्रवणावनलयस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा तथा समस्तदेवानां तेजोराशी समुद्भवाम् तां विलोक्यमुदं प्राभुरमरामयि सार्तिता चूलं चूलात् विनिष्कृष्य तथौ दश्यै पिनाकतृक् सक्रं च तत्तवान् कृष्णः समुद्भात्य स्वसकृतः चङ्गं च वरुणः शक्तिं ततो दश्यै उदाचनः मारुतो दत्तवान् साभं पानपूर्णे तथेष् वज्रमिन्त्र समुद्भात्य कुलिशातमराधिभः ततो दश्यै सहस्राक्षो खण्डामैरवधात् गजात् कालदण्डाद्य मोदण्डं पाचं साम्बुपाधिर्दतौ प्रजापतिः सक्षमालां ततो ब्रह्मा कमण्डलुं समस्तरोमकूबेषु निजरस्मिन् दिवाकरः कालच्च दत्तवान् कट्कं दस्या च निर्मलं शूरोदच्छामलं हारमजरे च तथां परे चूडामणिं तदा दिव्यं कुण्डले कटकानि च अर्थचन्द्रं तदा शुभ्रं केयूरान् सर्वबाहुषु नोबुरौ विमलौ तत्वत् क्रैवेयकमनुत्तमम् अङ्गुलीयः रत्नानि समस्त च विश्वकर्मा तदौ दश्यै परशुञ्चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भत्यञ्चदंसनम् अम्लानभङ्गजाम्मालां शिरस्युरसिचापराम् अध तज्जलदिश्यस्यै बङ्गञ्जाधिशोभनं हिमवान्वाहनं सिंहं रत्नानि विवितानि च तथा वचून्यं सुरया पानपात्रं तनादिभग शेषच्च सर्वनाकेशो महामणिविभूषितं नाककारं ततो दश्यैतेय पृथिवीमिमाम् अन्यैरभिसुरैर्देवी भूषणैरायुदैस्तथा सम्मानिता ननाथोच्चैः साट्टहासं मुहुर्मुहुः दश्यानाथेन घोरेण कृष्णामाभूरितं नभः अमयतादिमहता प्रतिचप्तो महान् भूतु सुक्षुभूसकलालोकसमुत्रा च गम्भीरे सचालवसुधाचेलुः सकलाच्च महीधराः जये दि देवमुदा दामूसु दुष्टु दुष्टुवुर्मुणयच्छैनां भक्तिनं रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुप्तं त्रैलोक्ये ममाररयः सन्नत्ताकिल सैन्यास्ते संमुस् आकिमे क्रोधादा क्रोधादाभाष्यमहिशासुरः अप्यधावत तं सप्तमशेषैरसुरैर्वृतः सदत्सततो देवीं व्याप्त लोकत्रयं द्विषा पादाक्रान्त्या नतपुवं ग्रीडोल्लोकेतां परां शोभिदाशेषवातालां धनुष्या निश्वनेन तां दिशो भुजसहस्रेण समन्धाद्व्याभ्यासंसितां तथा प्रवृते युत्तं दयो देव्यासुरद्विषाम् शस्त्रास्त्रैर्बहुता मुक्तैराधीभितदिगन्तरं महिषासुरसेनाने चिशुराख्यो महासुरः युयुतेषाम रत्सायै चतुरङ्गबलान्वितः रतानामयुधैषट्भिरुद्राख्यो रता अयु महासुरः अयुत्य दयुतानां स सहस्रेण महाहनुः पञ्जासदभित्सुयुतैर शिलो माघ महासुरः अयुतानां स दैः षट्भिर्बाष्कलो युयुतेरणे परिवारित वृतो रतानां कोट्या च युक्ते युत्यत पिटालाख्यो युधानां च पञ्चाशत्पिरदायुतैः युयुतेषं यु यु संयुके तत्र रतानां परिवारितः अन्ये च तत्र युधाचो रथनाह हयैर्वृदाः युयुतोषं संयुके देव्या सह तत्र महासुरा कोटि कोटि कोटिकोटिसहस्रैस्तु रतानां तन्ति नाम तथा हयानां च वृतो युद्धे तत्रा भोन्महिषाशुरः दोमरैर्बिन्दिबालैश्च शक्तिभिर्मुसलैस्तथा युयुतोषं युके देव्या कट्कैः परशुभट्टिसैः केचिच्च शिक्षुभो शक्ति केचित्पासांस्तता परे देवीं कट्कप्रकारैस्तु ते मुदां हन्तुं प्रचक्रमुः शाबी देवी तदस्तानि चस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिचेत निजस्रास्त्रवर्षिणि देवी स्तूयमानासुरषिभिः मुमोषाशुर सुदेहेषु सु सहस्राण्यास्त्राणि सेश्वरी शोभीकृतो शोभिकृतो दुधडो देव्यावाहनकेशरी सचरासुरसैन्येषु वने शिव हुदाचनक निःस्वासान्मुमुसेयांसयुत्यमानारणेऽम्बिके தயவசத்திய சம்போத்தாணசிரக யுயுஸ்தேபரசுந்திபாசிபட்டிசை நாசயந்தோ சுரணா தேவி சத்துபம் அவையான் கண்காசபரே மருத்துங்க தைவா தமிகோஷவே தோதேவி திரிசூலேன கதையாசிவஷ்டிபி கட் காச்சோ நஜகமரான் பாதையமா சைவாண்டாஸ்வன விமோகித்தான் असुरान्भुविपासेन बद्ध्वा चान्यानघर्षयत् केचिद्विता कृतास्तीष्णैः कट्कबाधैस्तदा परे विबोधिता निबातेन कथया बुविचेरते वेमुच्च मुच्चकेचित् रुधिरं मुशलेन वृशं कथाः केशिन्निपतिता भूमौ पिन्ना शूलेन वक्षसि कृता केचित्रनाजिरे तेनानुकारिण प्राणान्मु सुस्त्री दसार्दनाः केशाञ्चिद्बाहवच्छिन्ना छिन्नग्रीवस्तदापरे चिरांसि पेदुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्गस्त्वबरे पेदुर्व्यामहासुराः येघबाग् वक्षि ಚರಣ ಕೇಸಿ ದೇವ್ಯಾತಃ ಬೀಚಾನೇ ಚಿರಸಿ ಬದಿತ ಪುನರು ಕಬಂಥುರ್ದೃಹೀತ ಪರಮತ ನಡ್ರೊಕ್ಷ ತತ್ರ ಯುತ್ ದೂರ್ಯಲಾಶ್ರಿಂತ ಕಬಚ್ಛಿನ್ನ ಚಿರಸಕ कचक्यतृष्टिबाणयः दिष्टदिष्टेदिभाषन्तो देवी मन्ये महाशुराः बाधितैरधनाघात् स्वैरसुरैच्छवसुन्धरा अकं व्यासा भवत्तत्र यत्राभूत् स महारणः शोणितौकामहानत्यसत्यस्तत्र प्रसुस्रुवुः मत्ये सा सुरसैन्यस्य वारणासुरवाजिनां क्षणेनदन्महासैन्यमसुरानां तताम्बिका निन्ये क्षयं यदा वक्निस्तृणतारो महाचयं स च सिंहो महानादमुसृजन् तुदकेसरः शरीरेभ्यो मरारीणामसुनिव विसिन्वति देव्या गणैश्चैस्तत्र कृतं युत्तं दत्तासुरैः यतैषां ऋदुषूर्देव पुष्पवृष्टिमुसो दिवि ॐ यदि श्रीमार्कण्ठेयपुराणे सावर्णिके मन्वन्तरे महात्म्ये द्विधित्यायः सम्पूर्णम्